मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्यस्य ग्रन्थस्य तत्र परिभाषाप्रकरणे वयं भवामः। अस्य प्रकरणस्य अस्माकम् 11 पाठः गतपाठः सम्पन्नः। तस्मिन् प्रकरणे अस्माभिः यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति परिभाषा पठिता। तस्याः परिभाषायाः च चेता स्तोता इत्यादीनि उदाहरणानि दृष्टानि। तत्रैव शुद्ध्युपास्यः इत्यपि कश्चन प्रयोगः तस्मिन् प्रयोगे अस्याः परिभाषायाः यत्रानेकविधमान्तर्यम् इत्यस्याः परिभाषायाः प्रवृत्तिः दृष्टा। किञ्च चेतास्तोता इत्यादिषु यावत् स्थानसाम्यमेव ग्राह्यम् इति एतस्य नियमस्य आन्तरतम्यपरीक्षायां कर्तव्यायां तत्र अप्रवृत्तिः अपि चिन्तिता स्फुटीकृता। एवञ्च ततः परं स्थानेन्तरतमः इत्यत्र स्थाने ग्रहणं नाम गतसूत्रात् स्थाने इत्यस्य पदस्य अनुवृत्त्या ग्रहणस्य शक्यत्वात् नाम गतसूत्रादेव तत्र स्थाने इत्यस्य पदस्य अनुवर्तनेन अन्तरतमः इत्येव सूत्रनिर्वाहः भवितुमर्हति स्म खलु। तथापि अत्र स्थाने इति ग्रहणं कृतम्। अतः तत् स्थाने ग्रहणेन तत्र ज्ञायते यत् अत्र विशिष्टः कश्चन नियमः अपेक्षितः अस्ति। अतः स च नियमः कः? यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इति। इदञ्च सूत्रकारस्य हृदयम् अस्माकं कृते उत्तरवर्ती ऋषिः ज्ञापयति, वार्तिककारो वा भाष्यकारो वा। अतः तेषां सकाशात् इमानि वचनानि लभ्यन्ते। नाम सूत्रपरिभाषात्वेन यानि परिभाषावचनानि न पठितानि तानि एवं रीत्या युक्त्या लभ्यन्ते, युक्त्या अस्माकं कृते उत्तरवर्तिभिः ऋषिभिः बोध्यन्ते। अतः इदं पठितम्। तदनन्तरं तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्य सूत्रस्य आरम्भः कृतः वर्तते। तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्य सूत्रस्य तत्र पदच्छेदः पदविभागादिकम् अस्माभिः दृष्टं। तत्र च अचि इति यथा लोके अधिकरणसप्तमी अस्माभिः दृश्यते तद्वद् अचि इत्यत्र नाम अज्वर्णानाम् अधिकरणत्वं न भवितुम् अर्हति। यथा कस्यचित् आधेयस्य आधारत्वेन आसन्दोत्पीठिकादयः भवन्ति तद्वत् इमे वर्णाः वर्णान्तरस्य अथवा पदार्थान्तरस्य तत्र अधिकरणत्वं न भजन्ते इति कृत्वा तस्य तु अत्र सम्भवः एव नास्ति। तर्हि किं कर्तव्यं? तर्हि सतिसप्तमी एका सप्तमी एकः प्रकारः सप्तम्याः वर्तते। सः प्रकारः अत्र आश्रयणीयः स्यात्। परन्तु तादृशे प्रकारे आश्रिते अपि तत्र नाम व्यवहिते अव्यवहिते च इकः यण् भवति इति एतादृशः सूत्रार्थः लभ्यते, यः तु नापेक्षितः। अचि सति इकः यण् स्यात् इति एतादृशः सूत्रार्थः लभ्यते। सः सूत्रार्थः तु नापेक्षितः। अथवा अचि सति पूर्वस्य परस्य वा इकः यण् स्यात् इति एतादृशः सूत्रार्थः लभ्येत, यस्तु नापेक्षितः। तेन समिधम् इत्यत्रापि मकारोत्तरवर्ती इकारः यः तस्यापि यण् स्यात्। दध्युदकम् इत्यत्र तत्र नाम अचः परतः विद्यमानः यः वर्तते उकारः तस्यापि यण् स्यात्। अनिष्टानि रूपाणि अत्र प्रसूतानि भवेयुः। यदि सतिसप्तमी आरभ्येत तर्हि अर्थः कः अपेक्षितः? अर्थः अयमेव अपेक्षितः यत् अव्यवहितः एव अचि भवति, न व्यवहिते कः यण् इति। अपि च पूर्वस्य एव भवति, न परस्य कः यणादेशः इति एतादृशः अर्थः लभ्येत इति एतदर्थम् इदम् आरभ्यते। किम् आरभ्यते? तस्मिन् इति निर्दिष्टे पूर्वस्य इति सूत्रम्।
इति एतावान् विषयः तस्मिन् इति निर्दिष्टे पूर्वस्य इति इत्यस्य सूत्रस्य अवतरणिकासहितः एतावान् विषयः अस्माभिः गते पाठे पठितः। एवञ्च एषः विषयः एकादशपाठस्थः विषयः अयम् आसीत्। इदानीं तावत् परिभाषाप्रकरणस्यास्य 12 पाठः आरब्धः भवति। अस्तु, तस्मिन् इति निर्दिष्टे इति सूत्रात्मिकां परिभाषां कथं बोधयन्नस्ति व्याख्याता तद् अस्माभिः इतः आरब्धव्यं वर्तते। अन्तिमा पङ्क्तिः गतपाठे अस्माभिः व्याख्यायाः एवं पठिता आसीत्। तत्र अव्यवहित एव अचि भवति न व्यवहिते पूर्वस्यैव भवति न परस्य इति एतदर्थम् इदमारभ्यते इति इतः अग्रे पठनीयम्। इतः अग्रे पङ्क्तिः भवति एवं तस्मिन्निति न तच्छब्दः स्वरूपपरः। समीचीनं। तत्र उच्यते किल किं स्वं रूपं शब्दस्य शब्दसंज्ञा। नाम शब्दशास्त्रे शब्दस्य स्वकीयं यद्रूपं तदेव गृह्यते, न तु तस्य अर्थः पर्यायशब्दो वा अथवा न च तस्य नाम परन्तु एषः नियमः संज्ञाविषये न। अशब्दसंज्ञा शब्दशास्त्रे या संज्ञा तां विना इति अस्माभिः पूर्वं पठितं। परन्तु अत्र सः नियमः न प्रवर्तते। क्व तस्मिन् इति निर्दिष्टे पूर्वस्य, नाम अत्र तस्मिन् नाम अस्मिन् सूत्रे तस्मिन् इति यत्पदं पठितं तत्र तस्य स्वरूपस्य ग्रहणं न भवति। यदि स्वरूपस्य ग्रहणं स्यात्, तस्मिन् इत्यत्र विद्यमानस्य स्वरूपस्य ग्रहणं स्यात्, तर्हि किं स्यात् कथयति। तथा सति तस्मिन्नणि च युष्माकास्माकौ इत्यादावेव प्रवर्तेत। समीचीनं। नाम तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा यत्र साक्षात् सूत्रेषु तस्मिन् इति शब्दः पठितः वर्तते। नाम यदि तस्मिन् इति निर्दिष्टे इत्यस्मिन् सूत्रे तस्मिन् इति शब्दः स्वरूपपरः गृहीतः, नाम तस्य स्वकीयं यद् रूपं वर्तते स्वं रूपं शब्दस्य इति नियमानुसारं तस्य स्वकीयं रूपमेव यदि गृहीतं, तर्हि अग्रे गत्वा तत्र पञ्चमाध्यायादिषु तस्मिन्नणि च युष्माकास्माकौ नाम तस्मिन् अणि परतः, तर्हि तत्र अणि इत्यादि सप्तम्यन्तेन सह तस्य विशेषणपदं तस्मिन् इति रूपेण अपि यत्र यत्र पठितं वर्तते तत्र एव अस्याः परिभाषायाः प्रवृत्तिः स्यात्। कस्याः? तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्याः परिभाषायाः तत्रैव प्रवृत्तिः स्यात्। कथयति अग्रे इत्यादौ एव प्रवर्तेत। नाम सा परिभाषा तस्मिन्नणि च युष्माकास्माकौ इति सूत्रसन्दर्भे एव प्रवर्तेत, न तु इको यणचि इत्यादौ। अतः कुतः इको यणचि इत्यादौ तत्र तस्मिन् शब्दः न श्रूयते। इकः यण तस्मिन्नचि इत्येवं तु सूत्रं न श्रूयते। यथा तस्मिन् अणि च युष्माकास्माकौ इति श्रूयते। आम्, तत्र अणि इत्यनेनैव सिद्धे तस्मिन् इति किमर्थं पठितं तत्तु तत्रैव स्पष्टं भविष्यति। अतः तत्सूत्रं सद्यः व्याख्यातुं वयं न गच्छन्तः स्मः। तथापि अत्र विचारः यः प्रचलति सः विचारः तु अस्माभिः निश्चयेन अवगन्तुं शक्यते। तर्हि यदि नाम तस्मिन् इत्यस्य स्वकीयस्य अपि रूपस्य यदि ग्रहणं स्यात्, तर्हि तस्मिन्नणि च युष्माकास्माकौ इत्यत्रैव तस्य उपस्थितिः स्यात्, अन्यत्र उपस्थितिः न स्यात्। अन्यत्र क्व इको यणचि इत्यत्रापि तस्य उपस्थितिः न स्यात्। कस्य? तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषासूत्रस्य। कुतः? यतः इको यण तस्मिन्नचि अथवा इको यणचि तस्मिन् इत्येवं तत्र तस्मिन् शब्दः न श्रूयते। तर्हि किम् अत्र ग्राह्यं? नाम तस्मिन् इत्यनेन तर्हि किं ग्राह्यं? यदि तस्य स्वरूपं यदि न गृह्यते तर्हि तत्र तस्मिन् इत्यस्य अर्थः ग्राह्यः वा पर्यायशब्दः ग्राह्यः वा किं ग्राह्यं? तस्य स्पष्टता अग्रे क्रियमाणा वर्तते। कथयति किन्तु इको यणचि इत्यादि सूत्रगतस्य अचि इत्यादि सप्तम्यन्तपदस्य तस्मिन् इति अनुकरणम् अवगम्यते वा?
तस्मिन् इत्यत्र वस्तुतः मूलशब्दः कः? तच्छब्दः, दकारान्तः तद् इति शब्दः इत्यर्थः। तस्य सप्तमीविभक्तेः एकवचने खलु तस्मिन् इति पदं भवति, एवं किल? तर्हि का विभक्तिः तस्मिन् इत्यत्र? सप्तमी विभक्तिः अस्ति। अतः तत्र सप्तम्यर्थः ग्राह्यः। सप्तम्यर्थः अपि न, परन्तु सप्तम्यां विभक्तौ शास्त्रे यानि यानि सप्तम्यन्तपदानि पठितानि वर्तन्ते तानि सप्तम्यन्तपदानि अत्र तस्मिन् इति शब्देन ग्राह्यानि। तदेव कथयति। पुनः एतां पङ्क्तिं पश्यन्तु, अवगतं भविष्यति। किन्तु इको यणचि इत्यादि सूत्रगतस्य आदिसूत्रेण तत्र अन्यानि तानि सर्वाणि सूत्राणि प्रायशः अत्र ग्राह्यानि, येषु सप्तम्यन्तं पदं भवति। यथा इको यणचि इत्यत्र अचि इति अस्ति। अतः कथयति इत्यादिसूत्रगतस्य अचीत्यादि सप्तम्यन्तपदस्य, नाम तत्र अचि इति इत्यादीनि यानि सप्तम्यन्तपदानि वर्तन्ते तेषां पदानाम् इत्यर्थः। तत्र एकवचनत्वेन उक्तमस्ति। अचि इत्यादि सप्तम्यन्तपदस्य तस्मिन् इति अनुकरणं, नाम तेषां पदस्य तत्र तस्मिन् इत्यनेन अनुकरणं क्रियते। नाम सप्तम्यन्तानि यानि पदानि सन्ति तानि पदानि अत्र तस्मिन् इति शब्देन निर्दिष्टानि वर्तन्ते इत्यर्थः। नाम तस्मिन् इति तेषां सप्तम्यन्तानाम् अनुकरणम् अत्र वर्तते इत्यर्थः। इतोपि सरलतया यदि कथयामि तर्हि शास्त्रे विद्यमानानि सप्तम्यन्तपदानि अत्र तस्मिन् इति शब्देन उच्यन्ते, कथ्यन्ते। नाम तेषां सप्तम्यन्तानां निर्देशः एतेन तस्मिन् इति शब्देन अथवा तस्मिन् इति पदेन क्रियते। अतः तेषाम् अनुकरणार्थम् अत्र तस्मिन् इति शब्दः पठितः। तर्हि तस्मिन् इत्यनेन किं ग्राह्यम्? अत्र विद्यमानेन तस्मिन् इति पदेन किं ग्राह्यं? नाम शास्त्रे इको यणचि इत्यादि शास्त्रे सर्वत्रापि अष्टाध्याय्यां सप्तम्यन्तं पदम् एतेन तस्मिन् इति शब्देन ज्ञातव्यम् इत्यर्थः। ज्ञायते। अग्रे कथयति। तर्हि एतावान् विषयः स्पष्टीकृतः। एतावता अस्माभिः किं ज्ञातं? नाम अत्र स्वं शब्दस्य इति नियमः तस्मिन् इत्यस्य विषये नोपतिष्ठते। कुतः नोपतिष्ठते? व्याख्यानात्। व्याख्यानात् विशेषप्रतिपत्तिर्नहि सन्देहादलक्षणं। व्याख्यानतो विशेषप्रतिपत्तिर्नहि सन्देहादलक्षणम् इत्यपि काचित् परिभाषा वर्तते। तस्याः अपि चर्चा भविष्यति आगते काले। अस्तु। तर्हि व्याख्यानं च कथं? नाम अत्र इदमेव खलु व्याख्यानं। तर्हि तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यत्रैव अस्याः परिभाषायाः उपस्थितिः भविष्यति। इको यणचि इत्यत्र न भविष्यति। इको यणचि इत्यत्रापि अपेक्षते। तर्हि किं कर्तव्यं? तर्हि स्वं शब्दस्य शब्दसंज्ञा इति नियमः अत्र न प्रवर्तते। तर्हि तस्मिन् इत्यस्य भिन्नः एव अर्थः तत्र ग्राह्यः। तस्मिन् इत्यस्य अर्थः तर्हि भवति शास्त्रे प्रयुक्तानि सप्तम्यन्तपदानि इति। समीचीनम्। अग्रे गच्छामः। अग्रे किं कथयति? इतीत्यनन्तरं, नाम सूत्रे इति इति पठितं खलु, तस्मिन् इति तस्मात् अनन्तरं तत् कथयति। इतीत्यनन्तरं नाम इति इत्यस्मात् अनन्तरं गम्ये अर्थे इति शेषः, नाम गम्ये अर्थे इति योजनीयम् इत्यर्थः। समीचीनं। तर्हि पश्यन्तु, सूत्रम् एवम् अवगन्तव्यमिति। तस्मिन् इति गम्ये अर्थे इति तत्र योजनीयं। किं? सूत्रस्य स्पष्टतया अवगमनाय। अस्तु, अग्रे पठामः। निरिति नैरन्तर्ये, इदानीं निर्दिष्टे इत्यस्य अर्थं बोधयन् अस्ति। एतावता तस्मिन् इति अनयोः द्वयोः तत्र अर्थः अथवा इति इत्यनेन सह किं योजनीयं, किं योजयित्वा तत्र सूत्रार्थः अवगन्तव्यः इति बोधितवान्। इदानीं निर्दिष्टे, तस्मिन् इति निर्दिष्टे इत्यस्य अर्थं कथयन् अस्ति। कथयति निरिति नैरन्तर्ये, एवं खलु। नाम निर् इति तत्र उपसर्गः यः स्वीकृतः वर्तते अथवा प्रादिः यः स्वीकृतः वर्तते सः नैरन्तर्यार्थे भवति इति। अग्रे उच्यते तत्र यः धातुः वर्तते, क्व निर्दिष्टे इत्यत्र यः धातुः वर्तते
सः धातुः वर्तते उच्चारणे, दिशिरुच्चारणे। उच्चारणार्थे दिश धातुः, अतः निर उपसर्गपूर्वक दिश धातुः अत्र स्वीक्रियते, निर्दिश इति। क्व निर्दिष्टे इत्यत्र, तस्मात् अत्र निर उपसर्गपूर्वक दिश धातोः अत्र क्तप्रत्ययः क्रियते। अतः कथं रूपसिद्धिः भवति? निर्दिशत इत्यवस्थायां व्रश्च भ्रश्च सृज मृज यजराज भ्राज छचांशः इत्यनेन सूत्रेण षकारस्य स्थाने ष मूर्धन्यः षकारः भवति। निर्दिशत, ततः ष्टुनाष्टुः इत्यनेन सूत्रेण क्तप्रत्ययस्य तकारस्य स्थाने ष्टुत्वेन टकारः लभ्यते। निर्दिष्ट इति शब्दः निर्मितः भवति, तस्य सप्तम्यन्तमिदं। समीचीनम्। अग्रे कथयति, एवञ्च इको यणचि रायो हलि इत्यादिसूत्रेषु अचि हलि इत्येवं सप्तम्यन्तपदगम्ये अर्थे अकारादौ दध्यत्र सुध्युपास्य इत्यादि प्रयोगाणां निर्दिष्टे अव्यवहितोच्चारिते सति पूर्वस्य कार्यं भवति, न तु व्यवहितोच्चारिते नापि परस्य इति फलितः अर्थः। नाम एषः सूत्रार्थः अस्माकं सविधे लब्धः भवति इत्यर्थः। पुनः पश्यन्तु, एवञ्च इत्यतः आरभ्य, नाम तत्र तस्मिन् इति निर्दिष्टे इत्यनेन किम् अवगतं भवति इति आहत्य उच्यमानं वर्तते। एवञ्च इको यणचि रायो हलि इत्यादि सूत्रेषु अचि हलि इत्येवं रीत्या सप्तम्यन्तं यत् पदं श्रूयते, अचि हलि इत्येवं सप्तम्यन्तपदगम्ये अर्थे, नाम सप्तम्यन्तं यत् पदं वर्तते तत्पदद्वारा गम्यः यः अर्थः, गम्ये अर्थे कः, अचि इत्यनेन कः अर्थः अवगम्यते? अचः नाम स्वराः। हलि इत्यनेन कः अर्थः अवगम्यते इति चेत् व्यञ्जनानि अवगम्यन्ते। अतः अवगम्ये अर्थे अकारादौ, नाम अचि यथा अकारः वर्तते सः अकारः, हलि इत्यत्र च तानि व्यञ्जनानि ग्राह्यानि, आदिशब्देन तत्र व्यञ्जनानि, व्यञ्जनादौ इत्यपि अर्थः ग्राह्यः इत्यर्थः। अकारादौ दध्यत्र सुध्युपास्य इत्यादि प्रयोगदशायां, नाम दधि अत्र सुधी उपास्य इत्यादि प्रयोगदशायां निर्दिष्टे, निर्दिष्टे कस्मिन् निर्दिष्टे? नाम अव्यवहितोच्चारिते सति, नाम अव्यवहितोच्चारिते सति पूर्वस्य कार्यं, न अव्यवहितोच्चारिते सति नाम अव्यवहितार्थः कुतः लभ्यते? नाम तत्र अकारादौ परतः पूर्वस्य इति कार्यमुच्यते खलु। पूर्वस्य इति शब्दनिवेशेन एव वस्तुतः तत्र अव्यवहितार्थः लभ्यते। नाम अचिपरतः तस्मात् पूर्वं यः विद्यमानः भवति सः अव्यवहितः एव स्यात्, मध्ये तत्र केनापि व्यवधानं न कृतं स्यात्। तद् कथयति अव्यवहितोच्चारिते सति पूर्वस्य कार्यं भवति, न तु व्यवहितोच्चारिते, नाम मध्ये तत्र यथा समिधम् इत्यादिषु मध्ये तत्र कोऽपि वर्णः न स्यात्, नापि परस्य, अपि च न च परस्य भवति। एवं खलु, यथा दध्युदकम् इत्यत्र अच दधि इत्यस्य इकारः स्वीकृतः, इक् उदकम् इत्यस्य उकारः स्वीकृतः, तथापि न भवति। कुतः? पूर्वस्य इति साक्षादेव सूत्रे उक्तं खलु इति फलितः अर्थः। नाम एतादृशः अर्थः अस्माकं पुरतः आगत्य फलितः भवति, लब्धः भवति। अयं सूत्रार्थः लब्धः भवति कस्य? तस्मिन् इति निर्दिष्टे पूर्वस्य। नाम अयं सूत्रार्थः सूक्ष्मतया विस्तरेण च उक्तः अत्र केन? अनेन व्याख्यात्रा। अग्रे पश्यामः, अग्रे किं कथयति? व्यवधानञ्च वर्णान्तरकृतमेव निषिध्यते, न तु कालकृतम् इति। नाम अत्र यद् व्यवधानं वर्तते तद् व्यवधानं वर्णान्तरकृतमेव अत्र निषिध्यते। नाम अन्येन केनचित् अत्र मध्ये वर्णेन व्यवधानं न कृतं स्यात्। कालकृतं व्यवधानं तु अत्र नापेक्षितं। कालकृतः व्यवधानः भवति खलु, कालकृतमपि व्यवधानं भवति खलु, तादृशं व्यवधानम् अत्र न विवक्षितं, परन्तु वर्णान्तरकृतव्यवधानम् एव अत्र विवक्षितम् अस्ति। समीचीनं। कथयति अग्रे, इको यणचि इत्यादौ कालकृतव्यवधानस्य संहिताधिकारादेव निरासलाभात्। एवं खलु, तत्र संहितायाम् इति
इतः पूर्वं सूत्रं पठ्यते। अतः संहिता इति लभ्यते, अत्र अधिकारः लभ्यते। क्व इको एणचि इत्यादिषु सूत्रेषु। संहिता च का? परस्सन्निकर्षः संहिता इति अस्माभिः पठितं पूर्वं। वर्णानाम् अतिशयितः सन्निधिः संहिता संज्ञः स्यात्, संहिता स्यात् इति अस्माभिः पूर्वं पठितम्। अतः संहिता इत्यस्य अधिकारः अत्र वर्तते एव। अतः तस्य निरासः, कस्य निरासः? कालकृतव्यवधानस्य निरासस्तु संहिताधिकारादेव भवति खलु, वा न वा? यतः संहिता तत्रैव भवति यत्र कालकृतव्यवधानं न स्यात् इति अस्माभिः पूर्वं पठितमासीत्। कथयति? तेनैव, नाम संहितायामिति अधिकारेणैव, संहिताधिकारेणैव तत्र निरासः नाम निवृत्तिः भवति इत्यर्थः। तत्र कथयति, तत्र कालकृतव्यवधानस्यापि अनेनैव सूत्रेण निरासे, नाम कालकृतव्यवधानस्यापि एतेनैव सूत्रेण निरासः भवति खलु, निवृत्तिः भवति खलु। केन? तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यनेन सूत्रेणैव तस्यापि निवृत्तिः भवति। अतः कथयति संहिताधिकारस्य वैयर्थ्यापातात्, अन्यथा संहिताधिकारः यः वर्तते सः वैयर्थ्यमेव भजेत खलु। अतः व्यर्थः सन् संहिताधिकारः तत्र एतन्नियमं करोति, नाम अत्र तत्र कालकृतव्यवधानं न, परन्तु वर्णान्तरकृतव्यवधानम् एव अत्र अपेक्षितं वर्तते। अचः इकः च मध्ये। कालकृतव्यवधानस्य अभावः न, परन्तु वर्णान्तरकृतव्यवधानस्य अभावः अत्र अपेक्षितः। नाम व्यवधानं तु नापेक्षितं सर्वथा, कालकृतव्यवधानमपि वा भवतु वर्णान्तरकृतव्यवधानं वा भवतु, व्यवधानं तु नापेक्षितं। व्यवधानं तु नापेक्षितमेव, अव्यवधानमेव अपेक्षितं। नाम मध्ये अचः इकः अचः च मध्ये यः कोऽपि नापेक्षितः, अव्यवहितता एव अपेक्षिता, व्यवधानं नापेक्षितम्। अतः एवं रीत्या नाम किं कथ्यते, नाम अनेन सूत्रेणैव कालकृतस्यापि व्यवधानस्य निरासः भवति खलु। तर्हि संहिताधिकारः कुतः? वैयर्थ्यं खलु स्यात् इति चेत् वैयर्थ्यं नास्ति भोः। वैयर्थ्ये सति तत्र अयं नियमः कृतः, अयं नियमः तत्र ज्ञायते, नाम कालकृतस्य व्यवधानस्य निवृत्तिः अपि च वर्णान्तरस्य व्यवधानस्यापि निवृत्तिः। तदर्थम् अत्र नाम कालकृतव्यवधानस्य एव निवृत्तिः अत्र न विवक्षिता, परन्तु अथवा कालकृतव्यवधानस्य निवृत्तिः अत्र न विवक्षिता, अपि तु वर्णान्तरकृतव्यवधानस्य अत्र निवृत्तिः अपेक्षिता इति तत्र एतादृशव्याख्यानेन तत्र अयं विषयः स्पष्टः भवति। कथयति एवञ्च संहिताधिकारबहिर्भूताः, नाम संहिताधिकारे ये नान्तर्भवन्ति के? आनङ्कृतो द्वन्द्वे देवताद्वन्द्वे च इत्यादयः उत्तरपदे परतः आनङादिविधयः। ते विधयः यथा आनङ्कृतो द्वन्द्वे तत्र होतापोतारौ इत्यत्र होतृ इत्यस्य ऋ वर्णस्य स्थाने आनङादेशः क्रियते, तस्य आन् इति अवशिष्यते, नकारस्य लोपः भवति, अतः होतापोतारौ इति रूपं सिद्ध्यति। एवं देवताद्वन्द्वे च, देवतावाचकानां शब्दानां द्वन्द्वे सति अपि तत्र आनङ् भवति, यथा तस्य रूपं किम्? अग्नाविष्णुं इति। अतः कथयति संहिताधिकारबहिर्भूताः आनङ्कृतो द्वन्द्वे देवताद्वन्द्वे च इत्यादयः ये सन्ति विधयः, विधयः ये वर्तन्ते, आनङ् विधानस्य ये विधयः वर्तन्ते, ते संहितायाम् इति अधिकारे नान्तर्भवन्ति। इत्यादयः उत्तरपदे परतः आनङादिविधयः ते सर्वे, नाम एते सर्वेपि विधयः अग्नाविष्णु इति, अग्नाविष्णु इत्याद्यवग्रहे कालव्यवधानेपि भवन्ति इत्यर्थः। अग्नाविष्णु एतादृश तत्र कालव्यवधानं नास्ति यदि, तर्हि अपि आनङादयः विधयः भवन्ति।
अग्ना विष्णु इति इत्यादि अवग्रहे नाम कालव्यवधाने सत्यपि नाम कालव्यवधानराहित्ये अपि आनङादयः एते विधयः भवन्ति, अपि च कालकृतव्यवधाने सत्यपि आनङादयः एते विधयः भवन्ति इति कश्चन विचारः अत्र उक्तः वर्तते। अस्याः पङ्क्तेः स्पष्टता तु तत्र समासप्रकरणे आनङ्कृतो द्वन्द्वे इति सूत्रं यदा पठिष्यते, देवताद्वन्द्वे च इति यदा सूत्रं पठिष्यते, सम्यक्तया होतापोतारो इत्यस्य रूपस्य सिद्धिः, अग्नाविष्णु इत्यस्य च रूपस्य सिद्धिः अस्माभिः ज्ञाता भविष्यति। ततः परम् अस्याः पङ्क्तेः स्पष्टता भवति। अपेक्षितं चेत् समासप्रकरणं भवतां हस्ते अस्ति यदि, तर्हि तत्र आनङ्कृतो द्वन्द्वे देवताद्वन्द्वे च इति सूत्रद्वयं समीपे समीपे एव पठितं वर्तते। अतः तत्र गत्वा भवन्तः अङ्कन्या लेखितुं शक्नुवन्ति। अस्माभिः एतत् सूत्रद्वयं पठित्वा तत्र संज्ञाप्रकरणे या पङ्क्तिः पठिता तस्याः पङ्क्तेः स्पष्टता कर्तव्या अस्ति। अथवा तत्सूत्रं तत्रैव गत्वा सम्यक्तया अधुनैव अवगत्य आगत्य अत्र यदि पश्यन्ति पठन्ति तर्हि एषा पङ्क्तिः अपि अवगता भवति, स्पष्टा भवति। वस्तुतः अवगमनाय अत्र यः कोऽपि क्लेशः एव नास्ति। अत्र सामान्यः सरलः विषयः उच्यमानः वर्तते। नाम आनङ्कृतो द्वन्द्वे अपि च देवताद्वन्द्वे च एतैः ये आनङादिविधयः क्रियन्ते ते कालकृतव्यवधाने अपि प्रवर्तन्ते, अपि च कालकृत अव्यवधाने सत्यपि ते प्रवर्तन्ते इत्यर्थः। अतः एव अग्ना विष्णु इत्यत्र कालकृतव्यवधानं न दृश्यते, परन्तु अग्ना डैश् मध्ये स्थापितमस्ति खलु, अग्ना विष्णु इति तत्र कालव्यवधाने सत्यपि एते आनङादयः विधयः भवन्ति। कुतः? संहितायाम् इति अधिकारे ते विधयः न सन्ति इति एतदर्थम् अयं विचारः अत्र उक्तः। तावदेव। अग्रे कथयति, ये तत्सर्वम् अभिप्रेत्य पर्यवसन्नार्थमाह, एतं सर्वमपि विचारं मनसि संस्थाप्य पर्यवसन्नः अर्थः नाम अन्ततः लब्धः कः अर्थः, कः अर्थः अस्माकं सविधे उपस्थितः, तम् अर्थं कथयति इति। कमर्थं कथयति? सप्तमी निर्देशेन इत्यादिना। पश्यन्तु मूले कः अर्थः उक्तः। सप्तमी निर्देशेन विधीयमानं कार्यं, सप्तमी निर्देशेन इति अर्थः कुतः लब्धः? तस्मिन् इति निर्दिष्टे इत्यनेन। अतः सप्तमी निर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम् इति। उदाहरणं स्पष्टम् अस्ति, दृष्टमेव अस्माभिः। किं? दध्यत्र, का स्थितिः तत्र? दधि अत्र इति स्थितिः भवति। तर्हि तत्र यण केन क्रियते इत्युक्ते इको यणचि इत्यनेन क्रियते। तत्र सप्तम्यन्तं पदं किम्? अचि। अतः सप्तमी निर्देशेन नाम अचि इति सप्तम्यन्तपदनिर्देशेन विधीयमानं कार्यं किम् अस्ति? इक् स्थाने यणकार्यं विधीयमानं कार्यम् अस्ति। वर्णान्तरेण नाम अन्येन केनचन वर्णेन, केन वर्णेन? यण इति वर्णेन अव्यवहितस्य नाम अचिपरतः अव्यवहितस्य पूर्वस्य बोध्यं। तर्हि दधि अत्र इत्यत्र अचि सप्तम्यन्तेन कः निर्दिष्टः वर्तते? सप्तम्यन्तेन अचि इत्यनेन तत्र दधि अत्र इत्यत्र विद्यमानः अत्र इत्यस्य अकारः निर्दिष्टः वर्तते। अतः विधीयमानं कार्यं किमस्ति? इकः स्थाने यण इति कार्यं वर्तते। तद् वर्णान्तरं किं वर्तते? तद् य इति अव्यवहितस्य पूर्वस्य बोध्यं नाम अत्र इत्यस्य यः अकारः वर्तते तस्मात् अव्यवहितः पूर्वः कः वर्तते? इकारः। तस्य इकारस्य स्थाने एव भवति इत्यर्थः। वयं च पश्यामः दधि अत्र इत्यत्र इकार अकारयोः मध्ये वर्णान्तरं यत्किमपि नास्ति, अतः अस्य इकारस्य स्थाने यण भवति इति अत्र सूत्रस्य अर्थः। सूत्रस्य अर्थस्य च सामान्येन एकस्मिन् उदाहरणे मया भवतां सविधे प्रवृत्तिः प्रदर्शिता, यद्यपि तस्य प्रवृत्तिं तु भवन्तः जानन्ति एव। नाम तादृशानि उदाहरणानि बहुद्भिः असकृत्श्रुतानि सन्ति एव एतावता इति। परन्तु शास्त्रक्रमानुसारेण कथं प्रवृत्तिः तद् अस्माभिः इदानीं ज्ञायते। अस्तु, अग्रे कथयति,
इति सूत्राक्षरानुयायी पन्थाः इति। नाम तत्र सप्तमीनिर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य पूर्वस्य बोध्यम् इति यः सूत्रार्थः कृतः, सः सूत्रार्थः नाम तस्य सूत्रार्थस्य नाम सूत्रार्थरूपः यः पन्थाः यः मार्गः अत्र दर्शितः सः सूत्राक्षरानुयायी वर्तते। नाम सूत्रस्य अक्षराणि यानि वर्तन्ते तानि तेषाम् अक्षराणाम् अनुयायी भवति एषः पन्थाः। एषः पन्थाः कः नाम सूत्रार्थकरणस्य यः अयं प्रकारः वर्तते सः प्रकारः सूत्रस्य यानि अक्षराणि वर्तन्ते तानि अक्षराणि आदाय अयं सूत्रार्थः कृतः वर्तते इत्यर्थः। यद्यपि व्याख्यात्रा अपि सूत्रार्थः उपरि कृतः, परन्तु व्याख्यात्रा तत्र इतोपि सरलीकृत्य दीर्घः सूत्रार्थः अधिकस्पष्टतायै अस्माकं कृते उक्तः। समीचीनम् इति कश्चन विचारः एतावत्पर्यन्तं विहितः। अग्रे एतत् सूत्रसम्बद्धाः एव केचन विचाराः वर्तन्ते, ते विचाराः अपि विचारणीयाः। मन्ये एतावान् विषयः भवतां स्फुटः स्यात् इति भावयामि। अग्रे गच्छामः, अग्रिमां पङ्क्तिं प्रविशामः। किं कथयति? अतिशायने तमप् एकं सूत्रं वर्तते। अतिशायने तमभिष्ठनौ इति। यथा सज्जनः अतिशयेन सज्जनः इत्यस्मिन् अर्थे तमप्रत्ययः भवति। सज्जनतमः इति कथयामः। सद्यः एव गतसूत्रे अस्माभिः स्थानेन्तरतमः तमप्रत्ययस्य उदाहरणं दृष्टं। तर्हि तत्र तमप्रत्ययः केन? अतिशायने तमभिष्ठनौ इत्यनेन सूत्रेण अन्तरशब्दात् तमप् इति प्रत्ययः विहितः। अन्तर् इति शब्दः तत्र सादृश्यवाचकः, तस्मात् अतिशयसादृश्यकथनाय तमप्रत्ययः क्रियते। अतः तत्र उच्यते उदाहरणं रूपं सिद्धं भवति अन्तरतमः इति। एवमेव अत्रापि अत्र कः विचारः? अत्र तु भिन्नः विचारः। नाम मया एकम् उदाहरणं भिन्नं भवतां पुरतः उपस्थापितं। सज्जनतमः इति किं कथयति? अत्र कः विचारः? सः तु श्रोतव्यः। अतिशायने तमभिष्ठनौ इत्यत्र तु नेयं परिभाषा प्रवर्तते। यथा अस्माभिः षष्ठीस्थाने योगः इति परिभाषाविषये पठितं खलु। इको यणचि इत्यादिषु इकः इति षष्ठीया अनिर्धारितसम्बन्धविशेषा षष्ठी वर्तते। तत्रैव इको यणचि इति परिभाषा तत्र षष्ठीस्थाने योगः इति परिभाषा उपतिष्ठते। यत्र तु षष्ठी अनिर्धारितसम्बन्धविशेषा नास्ति, यत्र यस्याः षष्ठ्याः सम्बन्धः निर्धारितः वर्तते तत्र तु सा नोपतिष्ठते। यथा उदूपधाया गोहः, एवं खलु। तत्र गोहः इत्यत्र षष्ठीस्थाने योगः इति परिभाषा नोपतिष्ठते। तद्वद् अस्याः परिभाषायाः विषये अपि अस्ति। किम् अस्ति नाम एषा परिभाषा सर्वत्रापि यत्र यत्र सप्तमी श्रूयमाणा वर्तते तत्र नोपतिष्ठते। अतः तादृशः विचारः इदानीम् अत्र अस्माभिः अस्ति ज्ञातव्यः। समीचीनं। तत्र कारणं किं तद् कथयति अग्रे। किं तदेव तदेव प्रतिपाद्यमानं वर्तते। नाम इतः परम् अस्माभिः एषा एव स्पष्टता अत्र कर्तव्या वर्तते। नाम किं तस्मिन्निति निर्दिष्टे पूर्वस्य इति शास्त्रे यत्र कुत्रापि सप्तमी श्रूयमाणा वर्तते तत्र सर्वत्रापि उपतिष्ठते वा इत्येतत् न। तस्मिन्निति इति परिभाषा सर्वत्र नोपतिष्ठते। तदेव उच्यते किम् अतिशायने तमभिष्ठनौ इत्यत्र तु नेयं परिभाषा प्रवर्तते। नाम अत्र अतिशायने इति सप्तमी श्रूयते खलु। अतिशायन इति शब्दस्य सप्तमी विभक्तेः एकवचने अतिशायने इति सप्तमी श्रूयते। अतः तत्र तु एषा परिभाषा नैव प्रवर्तते। कुतः न प्रवर्तते तदग्रे उच्यते। सप्तम्यन्तातिशायनपदार्थस्य
नाम सप्तम्यन्तं यद्वर्तते नाम सप्तम्यन्तेन निर्दिष्टः यः वर्तते कः अतिशायनपदार्थः सप्तम्यन्तातिशायनपदार्थस्य शब्दरूपत्वाभावेन अव्यवहितोच्चारितत्वरूपनिर्दिष्टत्व असम्भवात्। समीचीनं। नाम यथा पश्यन्तु, सज्जनशब्दात् तमपप्रत्ययः विहितः वा न वा? सज्जनतमः अथवा अन्तरशब्दात् अन्तरतमः इत्युच्यते। तत्र अर्थः उच्यते किं नाम अतिशायने तमप भवतु इति। अतिशायनार्थः तत्र कश्चन विवक्षितः भवति, एवं खलु? अतिशायनः कश्चन शब्दविशेषः न विवक्षितः तत्र। अतिशायने तमप् भवतु यदि तत्र अतिशायनशब्दस्य स्वस्य रूपस्य ग्रहणं यदि स्यात् तर्हि तु अतिशायनशब्दे परतः तमप् स्यात्। तर्हि तु सज्जनशब्दात् तमप् कदा स्यात्? यदा सज्जनशब्दात् परतः अ त इ श आ य अ न अ इति एतादृश आनुपूर्विरूपः अतिशायनशब्दः स्यात्। तर्हि तु सज्जनतमातिशायन इत्येव प्रयोगः सर्वत्र स्यात्। तर्हि तु स्थानेन्तरतमः अन्तरतमः इति प्रयोगः अपि न स्यात्, परन्तु स्थानेन्तरतमाशायन स्थानेन्तरतमशायन अथवा स्थानेन्तरतमशायनः इति वा किमपि प्रयोगः स्यात्। परन्तु अतिशायने तमविष्ठनौ इत्यत्र अतिशायना इति शब्दद्वारा तत्र तस्य स्वस्य रूपस्य ग्रहणं न क्रियते, परन्तु तेन अर्थविशेषः तत्र उच्यते। अर्थविशेषस्य तु शब्दत्वं न भवति, शब्दस्वरूपत्वं न भवति। अर्थस्तु अर्थः भवति, अर्थः शब्दः न भवति। शब्दः अर्थः न भवति, अर्थः शब्दः न भवति। आम्, उभयोः कश्चन सम्बन्धः वर्तते। नाम शब्देन अर्थः बोध्यते, परन्तु अर्थस्य शब्दत्वं न भवति इति बुद्धौ स्थापनीयं। तदेव अत्र उच्यमानं वर्तते। किम्? अतिशायनतम इत्यत्र तु नेयं परिभाषा प्रवर्तते। सप्तम्यन्त अतिशायनपदार्थस्य नाम अतिशायने इति यत् पदं वर्तते तस्य यः अर्थः वर्तते तस्य अर्थस्य शब्दरूपत्व अभावेन नाम तस्य अर्थस्य तु शब्दत्वं न भवति, शब्दरूपत्वम् अर्थस्य न भवति। अर्थः तु बुद्धिगम्यः कश्चन विषयः, सूक्ष्मः विषयः। अतः शब्दरूपत्व अभावेन अव्यवहितोच्चारितत्व रूपनिर्दिष्टत्व असम्भवात् इति। नाम तस्य यदा शब्दरूपत्वमेव नास्ति, नाम अतिशायार्थः यः वर्तते तस्य अर्थस्य यदा शब्दत्वमेव नास्ति तर्हि तस्य अव्यवहितत्वेन तत्र अव्यवहितत्वेन उच्चारितत्वमपि तस्य न सम्भवति। नाम अर्थस्य उच्चारणं न सम्भवति खलु। अतः तादृश अव्यवहितोच्चारितत्वरूपनिर्दिष्टत्वस्य असम्भवः तस्य भवति। नाम अव्यवहितत्वेन कस्य उच्चारणं सम्भवति? यस्य किमपि रूपम् अस्ति, स च कश्चन शब्दः। यथा अचिपरतः इक् अथवा इक् इत्यस्मात् परः अच्। अतिशायनस्तु तत्र कश्चन अर्थविशेषः उक्तः। अर्थस्य शब्दत्वमेव नास्ति तर्हि तस्य अव्यवहितत्वेन पूर्वत्वेन वा परत्वेन वा यत्र कुत्रापि तस्य उपस्थितिरेव न भवति। अतः अतिशायने तमविष्ठनौ इत्यादिषु स्थलेषु अतिशायनादीनां शब्दानाम् अर्थपरतया ग्रहणत्वात् तेषां शब्दत्वं न भवति इति कृत्वा तत्र तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषा अपि नोपतिष्ठते। तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषायाः स्थानं तदेव यत्र कस्यचित् शब्दस्य स्वस्य रूपस्य ग्रहणं क्रियते अथवा शब्दः यत्र गृह्यमाणः भवति। अर्थग्रहणाय यत्र सप्तमी एषा प्रयुक्ता वर्तते तत्र तस्मिन् निर्दिष्टे पूर्वस्य इति परिभाषा नोपतिष्ठते। तर्हि भवन्तः वदेयुः अतिशायने तमविष्ठनौ इत्यत्र अतिशायने इति अर्थः एव कुतः गृहीतः इत्येतत् तत्तु व्याख्यानात्। तद्व्याख्यानं च अस्माभिः तद्धितप्रकरणे इतोपि श्रोष्यते, ज्ञास्यते। कथं तत्र अतिशायने इति अर्थार्थम् एव पठितः वर्तते शब्दः, न तु
शब्दस्वरूपार्थं पठितः वर्तते सः शब्दः अथवा तत्पदम् अतिशायने इति। समीचीनम्। अतः जागरूकैः भाव्यम्। अत्र तस्मिन् इति निर्दिष्टे इति परिभाषा उपतिष्ठते वा न वा इति एतस्य निर्णयाय अस्माभिः अवश्यं तत्र बुद्धिः कर्तव्या। नाम तत्र एतेन सूत्रेण अस्मिन् सूत्रे विद्यमानेन पदेन अर्थनिर्देशः क्रियमाणः वर्तते वा अथवा तस्य स्वस्य स्वरूपस्य ग्रहणं क्रियमाणं वर्तते वा इति तत्र अग्रे यद्यपि विषयः स्पष्टः भविष्यति, परन्तु अत्रापि अस्माभिः अवगन्तुं यत्नो विधेयः। अग्रे कथयति। अग्रे इतोपि विशिष्टः विचारः अस्ति, परन्तु रोचकः विचारः अस्ति। ध्यानेन शृण्वन्ति निश्चयेन अवगमनं भविष्यति। किं कथयति इति चेत् न चैवमपि कर्तृकर्मणोः कृति इत्यत्रापि अस्याः परिभाषायाः प्रवृत्तौ कर्तृषष्ठी कर्मणिषष्ठी च कृष्णस्य कृतिः जगतः कर्ता कृष्णः इत्यत्रैव स्यात्, न तु कृतिः कृष्णस्य जगता कृतिः कृष्णस्य कर्ता जगतः इत्यत्र इति वाच्यं। लक्ष्यानुरोधेन क्वचिदेवं जातीयकेषु अस्याः परिभाषायाः अप्रवृत्तिरिति स्नान्नलोपित सूत्रे भाष्ये प्रपञ्चितत्वात् इति सामान्येन मया मूलं पठितम्। अस्याः पङ्क्तेः स्वारस्यं तु अहं वदिष्यामि, कथयिष्यामि। सरलम् अस्ति, अतीव सरलम् अस्ति, परन्तु अस्मिन् विचारे प्रवेशात् पूर्वं केचन अंशाः ज्ञातव्याः। के अंशाः ते? एकं तु कर्तृकर्मणोः कृति इति सूत्रस्य सामान्येन अर्थः अस्माभिः अवगन्तव्यः। सरलः अस्ति, अतीव सरलः अस्ति, भवन्तः श्रुत्वैव अवगमिष्यन्ति। अपि च कर्तृकर्मणोः कृति इत्यस्य यद् उदाहरणद्वयं भवति तदुदाहरणद्वयम् अस्माभिः साधनीयं तावदेव। ततः परं किं कर्तृकर्मणोः कृति इत्यत्र कृति या सप्तमी श्रूयमाणा वर्तते तत्र सप्तम्याः श्रवणेन किं तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषा तत्र उपतिष्ठते वा न वा इति विचारः कर्तव्यः अस्ति अस्माभिः। परन्तु यद्यपि सिद्धान्तः अयमेव कर्तृकर्मणोः कृति इत्यादिषु एषा परिभाषा नोपतिष्ठते इत्येव सिद्धान्तः, परन्तु कथं नोपतिष्ठते इति कथं ज्ञातव्यम् इति चेत् तदर्थं कर्तृकर्मणोः कृति इत्यस्य सूत्रस्य सामान्यः वा परिचयः अपेक्षितः वा न वा? अपेक्षितः। तस्य च उदाहरणद्वयं यत् सिद्ध्यति तयोः उदाहरणयोः सिद्धेः सामान्यः प्रकारः, सामान्यः क्रमः अथवा सामान्यं ज्ञानम् अपेक्षितं वा न वा इति चेत् अपेक्षितम्। अतः कर्तृकर्मणोः इति सूत्रस्य सामान्यस्य तत्र अर्थस्य ज्ञानानन्तरमेव वयम् अत्र अस्याः नाम किमर्थं तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा कर्तृकर्मणोः कृति इत्यत्र कृतशब्दस्य कृतीति या सप्तमी श्रूयते तत्र उपस्थितिः न भवति इति ज्ञातुं शक्ष्यामः। अस्तु, कर्तृकर्मणोः कृति इति सूत्रं किं कथयति? तत्सूत्रं कथयति कृद्योगे कर्तरि कर्मणि च षष्ठी विभक्तिः भवति। कृद्योगे नाम कृदन्तस्य कस्यचित् पदस्य योगे सति कर्तरि अपि च कर्मणि षष्ठी विभक्तिः भवति। कर्तरि यद्यपि वयं सामान्येन जानीमः, उक्ते कर्तरि प्रथमा भवति, रामः गच्छति। अनुक्ते कर्तरि तृतीया भवति, रामेण गम्यते। परन्तु यदि कृदन्तेन योगः वाक्ये कृतः भवति तदा कर्तरि षष्ठी विभक्तिः भवति। एवमेव कृदन्तेन केनचन तत् कृति इत्यनेन किम् अवगम्यते? कृतप्रत्ययः अवगम्यते। कृतप्रत्ययः कश्चन इति कृत्वा प्रत्ययग्रहणे तदन्ताः ग्राह्याः। नाम कृदन्तं शब्दस्वरूपम् अथवा कृदन्तं पदम् अत्र गृह्यते कृति इत्यनेन। एवं खलु? तर्हि अर्थः कः? नाम कृदन्तेन योगे सति अथवा कृदन्ते सति अथवा कृद्योगे सति तत्र कर्तरि कर्मणि च का विभक्तिः भवति? षष्ठी विभक्तिः भवति। उदाहरणं पङ्क्तौ एव उदाहरणं दत्तमस्ति, तत् सामान्येन साधयामः। विशेषेण तु
कारकप्रकरणे साधयिष्यते। कर्तृकर्मणोः कृते इति सूत्रपठनवेलायां साधयिष्यते। ततः अपि पूर्वं तत्र महान् विषयः चर्चनीयः भविष्यति, ततः परमेव तस्य सिद्धिर्भविष्यति। अस्तु, तर्हि किमुच्यते? उदाहरणं पश्यन्तु। कर्तरि षष्ठीविभक्तेः, नाम कर्ता यः वर्तते, कर्तरि प्रथमा न च तृतीया, परन्तु षष्ठीविभक्तिः, तस्य उदाहरणम् अत्र। किम् उदाहरणं? कृष्णस्य कृतिः इति। तत्र कृदन्तं पदं यद्वर्तते, येन योगः कृतः वर्तते अस्मिन् वाक्ये, तद्वर्तते कृतिः इति। कुतः कृदन्तत्वं तस्य इति चेत् तत्र डुक्रियकरणे इति धातोः क्तिन् प्रत्ययः क्रियते भावे स्त्रियां। क्तिनः ति इति अवशिष्यते, अतः कृति मेलनेन कृति इति सिद्ध्यति। सुप्रत्ययः सस्यऋत्वे विसर्गे सति कृतिः, मतिः इति यथा स्त्रीलिङ्गे भवति तद्वत् कृतिः इत्यपि रूपं सिद्ध्यति। तर्हि एषा या कृतिः वर्तते, नाम कृतिः नाम एतद् यत् कार्यरूपं सर्वं दृश्यमानं वर्तते, एषा सृष्टिः, जगत्, वृक्षाः, जडजङ्गमादिकं सर्वं, तस्याः कृतेः कर्ता कः इति चेत् कृष्णः। नाम कृष्णः तस्याः कृतेः कर्ता वर्तते इति उदाहरणस्य विवक्षा। समीचीनं। तर्हि कर्ता कृष्णः वर्तते, कर्ता कृष्णः वर्तते इति कृत्वा तस्मिन् कर्तरि कया विभक्त्या भाव्यम् इति चेत् कर्तरि तत्र सामान्येन प्रथमा तु भवति प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इत्यनेन। यदि सः कर्ता उक्तः भवति, अनुक्तः भवति तर्हि तृतीया भवति। यदि तु तत्र कृदन्तेन योगः कृतः भवति तर्हि तु तस्मिन् न तु तृतीया भवति न च प्रथमा भवति, का विभक्तिः भवति? षष्ठी विभक्तिः भवति। अतः उदाहरणं किम् उदाह्रियते? कृष्णस्य कृतिः। अतः एव एषः प्रयोगः साधुत्वमपि प्राप्नोति। कृष्णः कृतिः इति चेत् अपेक्षितार्थलाभः न भवति। तर्हि अर्थः कः गम्यते? कृष्णः कृतिः वर्तते कस्यचित् अन्यस्य। तर्हि कस्यचित् अन्यस्य, पश्यन्तु पुनः तत्र अन्यस्य कर्तृत्वे सति तस्य अन्यस्य षष्ठीविभक्तिः श्रूयमाणा वर्तते। समीचीनं। न च तृतीया भवति, कृष्णेन कृतिः इत्यपि न भवति, षष्ठी एव भवति। अतः कृष्णस्य कृतिः इति कर्तरि षष्ठी एषा वर्तते। केन सूत्रेण विधीयते? कर्तृकर्मणोः कृतिः। समीचीनं। तत्र कर्तृकर्मणोः इति सप्तमी अस्ति तत्र, नाम कर्तरि कर्मणि च कृद्योगे षष्ठी विभक्तिः भवति। अतः एव एषा षष्ठी कृद्योगषष्ठी उच्यते। का षष्ठी? कृद्योगषष्ठी। नाम कृदन्तेन वाक्ये कृदन्तेन योगे सति या कर्तरि षष्ठी विधीयते सा षष्ठी कृद्योगषष्ठी भवति। एवम् इदानीं कर्मणि षष्ठ्याः उदाहरणं पश्यन्तु, वाक्ये एव वर्तते। किम् उदाहरणमस्ति? जगतः कर्ता कृष्णः। समीचीनं। कर्ता कः वर्तते? कृष्णः वर्तते। वाक्ये जगतः कर्ता कृष्णः इत्यत्र षष्ठी विभक्तिः कस्मिन् पदे श्रूयते? जगतः इत्यत्र पदे षष्ठी विभक्तिः श्रूयते। प्रथमा विभक्तिः क्व श्रूयमाणा वर्तते? कर्ता कृष्णः। तत्र कृष्णः इति यद्विशेषणं यद्विशेष्यं तस्य विशेष्यस्य विशेषणपदं किं भवति? कर्ता इति। कर्ता कीदृशं पदं वर्तते इति चेत् कृदन्तं पदं वर्तते। कथं? यतः तत्र कृधातोः त्रिच् प्रत्यये सति यद्रूपं पुल्लिङ्गे सिद्ध्यति कर्ता इति, तस्य कृदन्तत्वं वर्तते। कुतः? यतः त्रिच् प्रत्ययः कृत् प्रत्ययः वर्तते। यथा कृष्णस्य कृतिः इत्यत्र क्तिन् प्रत्ययः कृत् प्रत्ययः, तद्वद् अत्र जगतः कर्ता इत्यत्र कर्ता इत्यत्र त्रिच् प्रत्ययः क्तिन् प्रत्ययः वर्तते। अस्मिन् वाक्ये कृष्णः इति विशेष्यं भवन्तः त्यजन्ति चेदपि अस्माकम् अवगमनं भवितुम् अर्हति। जगतः कर्ता तावदेव
वस्तुतः तावति अंशे एव विचारः अस्ति वस्तुतः। अतः जगतः कर्ता इत्यत्र कृदन्तं वर्तते कर्ता इति, कुतः त्रिच अन्ते वर्तते। अतः कर्तृकर्मणोः कृति कर्म किं वर्तते, जगत्। यतः कृष्णः यः वर्तते अथवा कर्ता यः वर्तते सः कर्ता किं करोति, सः कर्ता जगत् करोति, अर्थात् जगतः निर्माणं करोति इत्यर्थः। अतः जगत् किं वर्तते, तत्र कर्म वर्तते। अतः अत्र कर्मणि अत्र द्वितीया न भवति, अथवा अन्या कापि विभक्ति कर्मणि अत्र न भवति, परन्तु अत्र कृद्योगे सति कर्मणि केवला एका एव विभक्तिः भवति, सा का, षष्ठी। अतः उच्यते जगतः कर्ता इति। द्वितीया तु अत्र अनिष्टा एव, कर्म अस्ति चेदपि द्वितीया अनिष्टा एव। यदि द्वितीया क्रियेत तर्हि जगत् शब्दस्य द्वितीया विभक्तेः एकवचने किं रूपं, जगत् इत्येव। तर्हि जगत्कर्ता इति अनिष्टः प्रयोगः स्यात्, जगत् कर्ता इति अनिष्टः प्रयोगः स्यात्। प्रयोगः कः अपेक्षितः, जगतः कर्ता इति। समीचीनं। तर्हि कर्तरि षष्ठ्याः उदाहरणम् अस्माभिः दृष्टं, कृष्णस्य कृति, तत्र कृष्णः कर्ता, अतः तत्र षष्ठी। कर्मणि षष्ठ्याः उदाहरणम् अस्माभिः दृष्टं, तत्र जगतः कर्ता, तत्र जगत् कर्म, अतः तत्र षष्ठी। कर्ता तु कर्ता एव अस्ति, कृष्णः। समीचीनम्। एतावान् विषयः ज्ञातः। अधुना अस्माकं सैद्धान्तिकः विचारः यः प्रवर्तते तस्य अत्र वयं चिन्तनं कुर्मः। किम् उच्यते, कः तत्र पूर्वपक्षः, नाम कर्तृकर्मणोः कृति। इदानीं वाक्यस्य आरम्भं कुर्वन्तु, पश्यन्तु। इदानीं वाक्यस्य अवगमनम् अचिरेण एव भवतां भविष्यति। किमुच्यते, न चैवमपि कर्तृकर्मणोः कृति इत्यत्रापि अस्याः परिभाषायाः प्रवृत्तौ कर्तृषष्ठी कर्मणि षष्ठी च, नाम तत्र कर्तृकर्मणोः कृति इत्यत्र तु अर्थः न खलु स्वीक्रियते। यथा अतिशायने तमभिष्टनौ इत्यत्र अतिशायार्थः स्वीक्रियते, न तु तस्य शब्दस्य स्वकीयं रूपं गृह्यते, एवं खलु। तादृशः तु अत्र विचारः नास्ति। अत्र कृत् इत्यस्य अर्थः न स्वीक्रियते, कृत् इत्यस्य स्वकीयं रूपमेव गृह्यते, नाम कृत् प्रत्ययः यः वर्तते तस्य स्वकीयं रूपमेव अत्र गृह्यते। यतः कृतिः इत्यत्र कृत् प्रत्ययः अन्ते वर्तते, अतः तस्य अर्थः अपि अस्ति, परन्तु सः स्वयमपि वर्तते तत्र। कः कृत् प्रत्ययः, सः कः, क्तिन्, क्व कृति इत्यत्र। एवमेव तत्र कर्ता इत्यत्रापि, जगतः कर्ता इत्यत्रापि तृजन्तत्वात् तस्य कृदन्तत्वं वर्तते एव खलु, वा न वा? अतः तत्र अतिशायने तमभिष्टनौ इत्यत्र यथा स्थितिः तद्वद् अत्र तु स्थितिः नास्ति खलु, एवं किल। अतः अत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थितिः स्यात् खलु, वा न वा? इदानीं पङ्क्तिम् अहं पुनः पङ्क्तेः समन्वयनं पुनः पश्चात् करिष्यामि, मां शृण्वन्तु आदौ। तथा चेत् तस्मिन् इति निर्दिष्टे पूर्वस्य इत्यस्य परिभाषा इत्यस्याः यदि अत्र उपस्थितिः स्यात् तर्हि कृतिपरतः कर्तरि षष्ठी स्यात्, कृतिपरतः कर्मणि षष्ठी स्यात् इति अर्थः स्यात्। कृति इत्यनेन कृदन्तत्वं गृह्यते, नाम कृदन्ते पदे परतः कर्तरि षष्ठी स्यात्, कृदन्ते परतः एव कर्मणि षष्ठी च स्यात् इति अर्थः स्यात्। तर्हि एतादृश अर्थे स्वीकारे कृष्णस्य कृतिः इत्यत्रैव षष्ठी प्रवर्तेत, अपि च कृष्णस्य कर्ता इत्यत्र एव षष्ठी प्रवर्तेत। कुतः? यतः तस्मिन् इति निर्दिष्टपरिभाषया कृदन्तं पदं परतः वर्तते, अतः कृदन्ते पदे परतः अव्यवहितस्य पूर्वस्य षष्ठी विभक्तिः स्यात्। अव्यवहितं पूर्वमत्र किं वर्तते इति चेत्
कृष्णस्य कृतिः इत्यत्र कृष्ण इति कर्ता, जगतः कर्ता इत्यत्र जगत् इति कर्म। समीचीनम्। अतः नाम कृदन्ते परतः एव अत्र षष्ठी प्रवर्तेत। यत्र तु कृदन्तं पूर्वं वर्तते, यथा उदाहरणम् अस्ति, कृतिः कृष्णस्य कर्ता जगतः। यथा एतद्वाक्यं वयम् एवमपि वदामः एव खलु, वक्तुं शक्नुमः एव खलु। कृष्णस्य कृतिः इति तु उच्यते एव, परन्तु कृतिः कृष्णस्य इत्यपि खलु उच्यते एव, तदपि वाक्यम् अशुद्धमिति तु नास्ति खलु। एवञ्च जगतः कर्ता इत्यपि उच्यते, परन्तु कर्ता जगतः इत्यपि खलु वदामः एव खलु किल। कर्ता जगतः इत्यपि उदाहरणम् असाधुः इति तु नास्ति खलु। परन्तु यदि तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा अत्रापि उपतिष्ठेत, क्व कर्तृकर्मणोः कृति, तर्हि कृतिः कृष्णस्य इत्यत्र कर्तरि कृष्णे षष्ठीविभक्तिः न स्यात्। कुतः? यतः कृदन्तं परतः नास्ति, अत्र कृदन्तं पूर्वं वर्तते। अत्र तत् किं? तत् कृति वा न वा? तस्मिन् इति निर्दिष्टे परिभाषा अत्र यदि उपस्थिता, तर्हि तु कृदन्तं परे एव अपेक्षितं सर्वदा। तर्हि कृतिकृष्णस्य इति तु वाक्यमेव न स्यात् कदापि, वा न वा? एवञ्च कर्ता जगतः कर्ता इत्यत्रैव कृदन्ते परतः एव षष्ठी स्यात्, परन्तु कर्ता जगतः इत्यत्र न स्यात्। कुतः? यतः कृदन्तं परतः नास्ति, कृदन्तं पूर्वम् अत्र अस्माभिः प्रयुक्तं वाक्ये। तर्हि तानि रूपाणि तु न लभ्येरन्, न सिद्ध्येयुः। कानि? जगतः कर्ता, कृतिः कृष्णस्य कर्ता जगतः इत्यादीनां रूपाणां तत्र उपलब्धिरेव न स्यात्। अतः तत्र उच्यते, नाम तत्र एतादृशसन्दर्भेषु नाम कृद्योगषष्ठीविधायकं यत् सूत्रं वर्तते, कर्तृकर्मणोः कृति, तत्र च या सप्तमी श्रूयमाणा वर्तते कृति इति, एतादृशेषु स्थानेषु एषा परिभाषा नोपतिष्ठते इति उच्यते। किमर्थं न उपतिष्ठते इति चेत् लक्ष्यानुरोधेन। लक्ष्यं किम् अस्ति तद् व्याख्यात्रापि वक्ष्यते। लक्ष्यं किम् अस्ति? लक्ष्यं कृष्णस्य कृतिः इत्यपि लक्ष्यं वर्तते, कृतिः कृष्णस्य इत्यपि लक्ष्यं वर्तते, नाम उभयथा प्रयोगः अपेक्षितः। जगतः कर्ता इत्यपि लक्ष्यं वर्तते। लक्ष्यं नाम उदाहरणम् अथवा प्रयोगः अथवा शिष्टप्रयोगपरम्परा। समीचीनं। जगतः कर्ता इत्यपि प्रयोगः अपेक्षितः, कर्ता जगतः इत्यपि प्रयोगः अपेक्षितः एव, वा न वा? अतः अत्र तस्मिन् इति निर्दिष्टे पूर्वस्य इति परिभाषा नोपतिष्ठते लक्ष्यं दृष्ट्वा। अतः यत्र लक्ष्यसिद्धिः तस्मिन् इति परिभाषया यत्र लक्ष्यसिद्धिः दध्यत्र शुद्ध्युपास्यः तत्रैव उपस्थितिः इको यणचि इत्यादिषु। यत्र तु लक्ष्यस्य सिद्धिः न असिद्धिः तत्र अस्याः उपस्थितिः न। इदानीम् अत्र या पङ्क्तिः उक्ता व्याख्यात्रा तां पङ्क्तिं पश्यन्तु एकवारं। यदि एतावता ध्यानेन श्रुतं भवद्भिः तर्हि एकवारपठनेनैव एषा पङ्क्तिः अपि तत्र स्पष्टतां यास्यति। किं कथितवान् पश्यन्तु। न चैवमपि कर्तृकर्मणोः कृति इत्यत्रापि अस्याः परिभाषायाः प्रवृत्तौ कर्तृषष्ठी कर्मणि षष्ठी च जगत् कृष्णस्य कृतिः जगतः कर्ता कृष्णः इत्यत्रैव स्यात्, न तु कृतिः कृष्णस्य कर्ता जगतः इत्यत्र इति वाच्यं। कुतः न वाच्यं तदग्रे कथयति। किं? लक्ष्यानुरोधेन क्वचित् एवं जातीयकेषु अस्याः परिभाषायाः अप्रवृत्तिः। नाम लक्ष्यानुरोधेन एषा परिभाषा अनित्यतां भजते। का? तस्मिन् इति निर्दिष्टे पूर्वस्य अप्रवृत्तिः इति श्नान्नलोपः इति एकं सूत्रं वर्तते। श्नान्नलोपः इति सूत्रे भाष्ये प्रपञ्चितत्वात् तत्र भाष्यकारस्य आज्ञा अस्ति अस्माकं कृते। भाष्यकारः पतञ्जलिवर्यः महर्षिः ऋषिः, तेन अस्माकं कृते एवं रीत्या तत्र प्रपञ्चनं नाम एतादृशं व्याख्यानं कृत्वा अस्माकं कृते बोधितं वर्तते। समीचीनम्। अग्रे कथयति, वस्तुतस्तु भाष्यानुसारेण अत्र सूत्रे निर्दिष्टग्रहणं
संहिताधिकारसूत्रञ्च विफलमेव इति इको एणचि इत्यत्र वक्ष्यते। तत्र वदिष्यामः। अधुना न उच्यते, नाम एषः कश्चन अन्यः विचारः उच्यते अत्र। नाम भाष्यानुसारेण अस्मिन् सूत्रे, कस्मिन् सूत्रे, तस्मिन्निति निर्दिष्टे पूर्वस्य, तस्मिन्निति निर्दिष्टे पूर्वस्य इत्यस्मिन् सूत्रे निर्दिष्टग्रहणं यद् कृतं, नाम निर्दिष्टे इति पदग्रहणं यद् कृतं तद्, अपि च संहिताधिकारसूत्रञ्च, नाम अत्र संहितायाम् इति अधिकारसूत्रं यद् वर्तते तद् नापेक्षितम्, अनयोः उभयोः विफलत्वमेव अस्ति इति वयं भाष्यानुसारम् इको यणचि इति सन्धिप्रकरणे इको यणचि इति सूत्रपठनवेलायां वक्ष्यामः, तत्र वक्ष्यते इत्यर्थः। समीचीनम्। इति एतावान् विषयः तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषा गतः वर्तते। अतः एतद् भवन्तः सुष्ठुतया अवधारयन्तु बुद्धौ, ततः परम् अग्रिमाः अपि परिभाषाः सरलतया बुद्धौ प्रवेक्ष्यन्ति। अद्य तावत् वयम् अत्रैव परिभाषाप्रकरणस्य अस्य 12 पाठम् अत्रैव उपसंहरामः। मङ्गलं भवति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।